சரி, ஓம் வக்ரதுண்ட மகாகாய சூரியகோடி சமப்ரப நிர்விக்னம் குரு மே தேவ சர்வகாரியேஷு சர்வதா சரஸ்வதி நமஸ்துப்யம் வரதே காமரூபிணி வித்யாரம்பம் கரிஷ்யாமி சித்திர் பவது மே சதா. குருர் பிரம்மா குருர் விஷ்ணு குருர் தேவோ மகேஸ்வர குரு சாட்சாத் பரம் பிரம்ம தஸ்மை ஸ்ரீ குரவே நம. நமஸ்கார சர்வேபிய. ஸ்ரீதே வாஸ்து. கத கட்சாயாம் வயம் அன்வய ரச்சனா இதி பாடஹ அஸ்மாபிஹி க்ரியதே. பூர்வமபி சஸ்யம் கக்ஷாயாமபி கிருதவந்தஹ ப்ராயஹ, கிந்து அத்ர புனர் புனரப்யாசம் இவ புனரா சிம்ஹாவலோகம் இவ வயம் புனஹ குர்மஹ. அத்தஹ தத்ர அன்வய ரச்சனா இதி கதம் வாக்யஸ்ய அர்த்தஸ்ய அவதாரணம் கரணீயம் இதி தத்ர பத்ததி அஸ்தி. பதச்சேதா இத்யாதி இத்யாதி அம்சாஹ சந்தி தத்ர பத்தத்யாம். கே கே அம்சாஹ தத்ர ஜானந்தி வா லக்ஷ்மண் மகோதய? ஆம், பிரதமம் பதச்சேதா சந்தி ச, அனந்தரம் வாக்கிய விசேஷணம், பிரதிபதார்த்தஹ, ததஃ பரம் வாக்கியச்சேதஹ அபி வெங்கட்ராம் மகோதய, பவான் ஏதத் பத்ததிம் பூர்வம் திருஷ்டவான் வா? இத்தூர்வம் பிரஷம் பூர்வம் இத்தி கிமபி கட்சாயாம் படித்தவான் வா? படித்தவான், பரந்து கீதசோபனம் புஸ்தகம் டவுன்லோட் சக்னவான். அஸ்து அஸ்து, அத கிரகாரியம் ஏமே நாகிருதவான். சிந்தா மாஸ்து. அஸ்து, இதானியம் சித்திரம் திருஷ்யதே வா? பதச்சேதா சந்திஹி, யத்ர யத்ர சந்திதுவாரா பதானாம் சம்யோகா அஸ்தி தத்ர பதானாம் சேதா கரணியம் தத்ர சந்தேஹே சமீகரணேன பதச்சேதா பவதி. கஹ கஹ சந்தி அஸ்தி இதி. அனந்தரம் சாமானிய அர்த்தஹ, சோ தத்ர குத்ர குத்ர அஸ்தி வாக்கியம், குத்ர ஸ்லோகஹ
लिखितम् अस्ति श्रुत्यां वा स्मृत्यां वा इत्यादि प्रश्नः ऐतिहासिकवाक्यं वा कुत्र श्लोकः भवति इत्यादि प्रश्नाः प्रश्नान् द्वारा वयं सामान्यार्थमपि ज्ञातुं प्रयत्नम् अस्माभिः कर्तव्यम् Only if you know the context, you can understand that you can begin to translate a sentence. Generally, context will become obvious once you read. Otherwise, it's good to know the context. Vakya Vishleshanam, Tatra Padanam Vivaranam, Pada Parichayaha Ityapi, Atra Kechana Madanti, Pada Parichayaha Iti. प्रतिपदार्थाः प्रतिपदार्थः शब्दानां शब्दानां पर्यायशब्दाः सो सिनानिम्स् वाट् आर् द अदर् मीनिङ्ग्स् आफ् दट् इति प्रतिपदार्थः अनन्तरं यत्र यत्र वाक्यं किञ्चित् दीर्घम् अस्ति तत्र प्रथमं वाक्यविभागं कुर्मः यदा तदा इत्यादि पदानि यदि वर्तन्ते तर्हि इट् इस् ईज़ी टु स्प्लिट् वाक्यस्य विभागं सरलं भवति विभागेन तस्य अन्वयः अपि भवितुम् अर्हति सरलरीत्या अनन्तरम् अन्वयः तात्पर्यः अन्वयः एव तत्रैव वाक्यस्य अर्थस्फुरणाय अन्वयः आवश्यकः नो चेत् इट् विल् आल् बि जम्बल्ड् वर्ड्स् इति किन्तु संस्कृते एतत्तु संस्कृतस्य वैशिष्ट्यमस्ति खलु सो द वर्ड्स् केन् बि रीअरेञ्ज् इन् एनी वे So that's the beauty of Sanskrit. And it comes as a slight price. The price you pay is you have to do anvaya. Correct? It's a price we pay. So Angla Bhashayam anvaya iti asti va? Anvayaha. Anvaya kramaha. Anvaya rachana iti asti va? Angla Bhashayam. अहं न जानामि पदच्छेदः सन्धिः अस्ति वा पदच्छेदः सन्धिः अपि नास्ति नास्ति पदच्छेदः नास्ति आङ्ग्लभाषायां वेङ्कटराम् महोदय अस्ति वा आङ्ग्लभाषायां पदच्छेदः नास्ति सन्धिः नास्ति अनन्तरं सामान्यतः तु प्रायः अस्ति एव अनन्तरं किं वाक्यविश्लेषणं प्रायः अस्ति खलु वाक्यविश्लेषणम् अस्ति आङ्ग्लभाषायां सब्जेक्ट् प्रेडिकेट् सिङ्गुलर् प्लूरल् इत्यादि वचनं अनन्तरं कञ्जङ्क्षन् इण्टर्जेक्षन् इत्यादि सन्ति खलु आङ्ग्लभाषायाम् अस्ति एव किन्तु अन्वयस्य इत्युक्ते पदानां रीअरेञ्ज्मेण्ट् इट्स् नाट् नीडेड् आङ्ग्लभाषायां नास्ति अतः सब्जेक्ट् आल्वेस् इस् इन् द बिगिनिङ्ग् आफ् द सेण्टेन्स् स्प्रेडिकेट् इस् अ बिट् लेटर् verbs ityadi they are located in their usual positions so some modification here there because you asked me I went there because you asked me to go
So there is some rearrangement, no? Tatrapi. So you can. Some rearrangement is possible. But not wholesale jumbling up of words. Tattu idanim samskrita bhashayam eva. Ataha anvaya vachana iti. Iti yatra. Tatra tasya pramukhatvam asti. Samskrita bhashayam. Samyak. पश्यामः एकवारं नमस्कारः नमस्कारः अत्र यत् अस्माभिः गतसप्ताहे पठितं तत्र किमपि शिष्यते वा इस् देयर एनी स्टेप् दट् इस् मिस्सिङ्ग् आकांक्षा आकांक्षा कुत्र आकांक्षा श्रूयते वा श्रूयते वा श्रूयते वा अस्तु श्रूयते आकांक्षा इति वाक्यविभागः आकांक्षा इति अत्र अस्ति स तदेव अत्र गतसप्ताहे वयं न कृतवन्तः सो यथा यथा अत्र पूर्वं श्लोकम् एवम् अस्ति प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येव आत्मना तुष्टः स्थितप्रज्ञस्तदोच्यते अत्र कथम् आकांक्षां कुर्मः वयम् भाग्य आकांक्षा इत्युक्ते वाक्यस्य रचना एव पदेन पदेन एकेन पदेन एकेन पदेन वाक्यस्य रचना अत्र किम् अस्ति पदच्छेदः सामान्यार्थः वाक्यविश्लेषणम् एतत् वयं कृतवन्तः प्रतिपदार्थः प्रजहाति कामान् सर्वान् पार्थ मनोगतान् आत्मनि आत्मना तुष्टः स्थितप्रज्ञः तदा उच्यते अस्तु वाक्यविभागः अस्ति प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् इति प्रथमवाक्यं वाक्यविभागे तृतीयः भागः आत्मनि एव आत्मना तुष्टः इति अस्तु मम सङ्गणकचित्रं दृश्यते वा दृश्यते इदानीम् आकाङ्क्षा कथं करणीयम् प्रथमं वाक्यं किं तत्र प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् क्रियापदं किं प्रजहाति प्रकर्षेण जहाति त्यजति सर्वं त्यजति प्रजहाति कः प्रजति प्रजहाति आकांक्षा इत्युक्ते किम्
पूर्वं कृतवान् वा लक्ष्मण महोदय भवान्? आकांक्षा इति पूर्वं भवान् कृतवान् वा? अत्र अन्वयरचना रचनायाम् अत्र एकः अंशः अस्ति, वन् स्टेप्. सो वि बिल्ड् द सेण्टेन्स् वर्ड् बै वर्ड्. प्रजहाति, सपोज् ऐ से आङ्ग्लभाषायां वदामि went means what? Is it a sentence? It's not a sentence. Went is not a sentence. Then what will you ask me? Bhavan kim prichati mam? Who went? Who went? Prathamam, tell me who went. Kaha gatavan? Balakaha gatavan. Astu, vakyam tu purnam eva. Kintu, idanim vishaya asti kalu. बालकः अनन्तरं किं पृच्छति भवान्? बालकः कुत्र गतवान्? बालकः कुत्र गतवान्? अथवा आर् इफ् द सेण्टेन्स् हेस् अब्जेक्टिव्स् टु बालकः, कीदृशः बालकः गतवान्? कः बालकः? पुनः कः इति भवान् पृच्छति माम्. बालकः तत्र यः पार्श्वे वसति सः बालकः. अथवा पुत्रस्य अनुजस्य बालकः, अनुजस्य पुत्रः बालकः. कः पुत्रः? कस्य पुत्रः बालकः? अनुजस्य पुत्रः बालकः इत्यादि. अनन्तरं किं पृच्छति भवान्? बालकः गतवान्, कीदृशः बालकः? बालकः कुत्र गतवान्? कदा गतवान्? कुत्र, कदा इत्यादि. कुत्र बालकः विद्यालयं गतवान्? अनन्तरं किं? कदा गतवान्? बालकः प्रातःकाले उत्थाय भोजनं कृत्वा अल्पाहारं खादित्वा गतवान्. प्रातःकाले षड्वादने गतवान्. कदा, कुत्र, कदा, किमर्थं, केन सह, कीदृशः बालकः इत्यादि प्रश्नं पृष्ट्वा उत्तरं दद्मः. उत्तरेण वाक्यस्य अनुसारेण एवं कुर्मः. यु हेव् टु सी द वर्ड्, सी द सेण्टेन्स्. तत्र वाक्यम् अस्ति अस्माकं पुरतः, सम्यक् दृश्यते. नौ हौ टु बिल्ड् द सेण्टेन्स् क्वश्चन् बै क्वश्चन्. वेङ्कटराव महोदय, अवगतं वा? इदानीं कुर्मः. अत्र भगवद्गीता श्लोकः अस्ति. प्रजा, फर्स्ट् यु हव् टु गेट् अ होल्ड् आफ् द वर्ब्. क्रियापदस्य अन्वेषणं कृत्वा क्रियापदस्य समीकरणं कृत्वा अत्र लिखितव्यं. प्रजहाति, कः प्रजहाति? कः प्रजहाति? न दृश्यते खलु? कः प्रजहाति? अत्र किमपि अस्ति वा? पुरुषः प्रजहाति. केचन पुरुषः. कश्चन पुरुषः. कः प्रजहाति? पुरुषः. कश्चन पुरुषः. पुरुषः अत्र लिखितं नास्ति. पुरुषः प्रजहाति अत्र लिखितम् अस्ति, नास्ति खलु? अत्र पुरुषः इति शब्दः अस्ति वा? अत्र नास्ति. सो वि आर् सप्लैङ्ग् दिस् वर्ड्. पुरुषः इति सप्लैड् वर्ड् इस् काल्ड् किम्? अध्याहृतं. अध्याहर्तव्यम्.
अध्याहृतम् अध्याहृतम् अध्याहारः अध्याहृतम् वा अध्याहारः अध्याहारः सो यू कैन सप्लाय सो हियर यू हैव फ्रीडम् नरः केचन नरः सो किमपि अत्र पुल्लिङ्गे वा स्त्रीलिङ्गे वा How will you decide? Because atra stree api bhavitum arhati kalu. Kaman sarvan dvitiya vibhakti hi stita prajnyaha. Stita prajnyaha iti pullingam. Ataha Lakshman Mahadeya tattu karma asti kalu. Kaman iti karma. There's no connection between karma and karta. अवगतं वा आम् सो स्थप्रज्ञः तुष्टः इत्यादि पुल्लिङ्गे लिखितं अतः अत्र पुल्लिङ्गशब्दमेव अस्माभिः उपयोगं कर्तव्यम् अस्तु पुरुषः प्रजहाति अनन्तरं पुरुषः किं प्रजहाति किं प्रजहाति पुरुषः कानि प्रजहाति किं प्रजहाति पुरुषः कामान् प्रजहाति पुरुषः कामान् कामान् प्रजहाति कामान् प्रजहाति उत्तमं कामान् प्रजहाति अनन्तरं कीदृशान् कामान् कीदृशान् पुरुषः कीदृशान् कीदृशान् कामान् कीदृशान् इत्युक्ते किं वाट् कैण्ड् वाट् कैण्ड् विशेषण विशेष्य व्हाट काइंड ऑफ डिजायर्स डज ही गिव अप मनोगतान कामान मनोगतान कामान मनोगतान वा मनोगतान कामान मनोगतान कामान अस्तु मनोगतान कामान प्रजहाति अस्तु अनन्तरं अनन्तरं किं कति केन् यु से कति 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 कियत् कामान् कियत् कामान् कीदृशान् कामान् पुनः कीदृशान् पुनः कीदृशान् कामान् प्रजहाति कियत् पुनः पुनः कीदृशान् वेङ्कटरामहोदय अवगच्छति वा भवान् अवगच्छामि इति प्रजहाति अस्तु सर्वान् सर्वान् कामान् प्रजहाति सर्वान् कामान् प्रजहाति अनन्तरं अनन्तरं सर्वान् कामान् प्रजहाति अनन्तरं मनोगतान् अपि अस्ति खलु मनोगतान् सर्वान् मनोगतान् कामान् सर्वान् मनोगतान्
कामान प्रजहति सर्वान मनोगतान कामान प्रजहति अनंतरम भवति आई थिंक इट्स हैज टू बी अध्याहृत और आत्मन्येव आत्मनातुष्टः भवति अनंतरम पार्थ इति इति अस्ति ओ पार्थ ओके यदा इति अस्ति हे पार्थ यदा कदा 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 यदा कदा सर्वान् मनोगतान् कामान् प्रजहति पुरुषः पुरुषः इत्यपि अस्ति तत्र कदा कदा पुरुषः सर्वान् मनोगतान् कामान् प्रजहति कदा इति कदा we can't put yada right because it's not why you can't put yada kimartham yada iti na vaktavya kimartham yada is if yada is not if yadi is when oh, when yeah yadi is if yada is when yeah. Oh okay so kada we can say yada yada when okay when yada okay yada iti atra yeah okay यदा आत्मन् यदा पुरुषः सर्वान् मनोगतान् कामान् प्रजहति यदा पुरुषः सर्वान् कामान् प्रजहति श्रूयते वा श्रूयते वा श्रूयते वा यदा सर्वान् यदा पुरुषः सर्वान् मनोगतान् कामान् प्रजहाति अनन्तरम् भवति नेक्स्ट् सेण्टेन्स् अग्रिम अस्तु वाक्यं सम्यक् सम्यक् इदानीं प्रथमं वाक्यं समाप्तं यदा सर्वान् मनोगतान् कामान् प्रजहाति अनन्तरम् अनन्तरं किम् आत्मन्येव आत्मना तिष्ठः भवति भवति इस् द क्रियापदम् अध्याहृत क्रियापदम् अत्र क्रियापदं किम् किम् अभवत् श्रूयते वा श्रूयते जगमर् वी कान्ट् सी यू बट् अस्तु अनन्तरं किम् इदानीं द्वितीयं वाक्यं अत्र भवति इति अपि लिखितुम् अर्हामः किन्तु अत्र अत्र
अन्यम् एकं क्रियापदम् अस्ति खलु क्रियापदं नास्ति नास्ति वा उच्यते उच्यते अस्ति खलु वाट् टु डू उच्यते But that's another sentence, right? Sita prajnyah tada uchyate. Dvitiya vakyam api yada atmanyeva atmana tushta bhavati. Yada eva va? Samyak. I like that idea. Yada sarvan manogatan kaman prajahati, yada atmani eva atmana tushta bhavati, tada saha sita prajnaha iti uchyate. Hello? Uttamam. I like that approach. Ataha, अत्र किं कर्तव्यं भवति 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 वा भवति वा भवति भवति अध्याहृतम् अध्याहार भवति किं भवति तुष्टः भवति तुष्टः भवति किं भवति कः भवति कः भवति तुष्टः भवति तुष्टः भवति वा सः भवति सः भवति सः भवति उत्तमम् उत्तमं सः भवति द्वयमपि अध्याहारः एव अध्याहार सः भवति सः पुरुषः भवति अनन्तरं किं भवति सः किं भवति सः किं भवति सः किं सः कः भवति कः भवति सः कः भवति तुष्टः भवति सः तुष्टः भवति सः तुष्टः भवति सः तुष्टः भवति सः अपि अध्याहारः एव भवति अपि अध्याहारः एव तुष्टः अनन्तरं केन तुष्टः भवति कस्मिन् तुष्टः पूर्वं पूर्णं वाक्यं किं कस्मिन् तुष्टः भवति पूर्णं वाक्यं सः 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 कस्मिन् तुष्टः भवति सः वर्षः केन तुष्टं भवति केन तुष्टः भवति सः आत्मना तुष्टः भवति सः आत्मना तुष्टः भवति सः आत्मना तुष्टः भवति
Atmana. Swayam eva asti. Swayam eva swasya. Swasya jnanena. Atma jnanena tushtaha bhavati. Atmana tushtaha. Anantara. Saha kasmin atmana tushtaha bhavati. Saha atmana kasmin tushtaha bhavati. Atmana kasmin tushtaha bhavati. Kasmin tushtaha bhavati. Lakshman Mahodaya, Uttaram Kim? Saha Astita Prajna Atmana Tushtaha Bhavati. Prashna Asti Kasmin. Iti Prashna Asti Kasmin. Chattami Vibhakti Kasmin. Atmane. Ayavard Mahode. Atmani. Atmana Atmani Tushtaha Bhavati. Atmana Atmani Tushtaha Bhavati. Saha Atmana Atmani Tushtaha. Atmani Tushtaha Bhavati. Atmani Tushtaha Bhavati. Swasmin Atmani. Atmani. Aham Purnaha. Aham Ananda Swarupaha. Iti Jnatva Atmani Tushtaha Bhavati. Idanim karaniyam tritiya vakyam yad tritiyam vakyam kim tritiyam vakyam uchyate kriyapadam uchyate kriyapadam uchyate kaha uchyate Kaha uchyate? Kaha uchyate? Kaha uchyate? Sita prajna uchyate. Saha uchyate? Saha uchyate. Saha uchyate. Athava Sita Prajna api. Sita Prajna also. Sita Prajna iti uchyate. Or Saha Kaha uchyate, Saha Sita Prajna. Sita Prajna iti uchyate. Sita Prajna iti uchyate. Sthita prajna ka uchyate? Sthita prajna. Sthita prajna uchyate. Sthita prajna uchyate. Idani purna. Kada. Tada api asti khalu. Kada. Kada sthita prajna iti uchyate. Tada. Kada. Kada sthita prajna iti uchyate. Tada. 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 Sthita prajna iti uchyate. Kim kim abhavat idaniyam pashyamaha. Atra prathamam vakyam asti. Prathamam vakyam. Prathamam vakyam prajahati ityadi krutva yada sarvan yada purushah sarvan manogatan kaman prajahati anantaram idanim dvitiyam vakyam
द्वितीयं वाक्यं किम्? यदा आत्मनि यदा सः आत्मना आत्मनि तुष्टः भवति आत्मना आत्मनि तदा आत्मनि तुष्टः भवति एवमेव कर्तव्यं तदा स्थिता प्रज्ञा तदा सम्यक् यदा सर्वान् मनोगतान् कामान् प्रजहाति पूर्णं वाक्यम् इदानीम् अन्वयः अन्वयः यदा पुरुषः यदा पुरुषः सर्वान् मनोगतान् कामान् प्रजहाति अनन्तरं यदा आत्मना आत्मनि एव तुष्टः भवति तस्य आत्मन यदा सः पुरुषः आत्मना आत्मनि तुष्टः भवति तदा तदा सः पुरुषः अपि लिखितुं शक्नुमः खलु सः पुरुषः स्थितप्रज्ञः इति उच्यते इति अत्र श्लोकस्य अन्वयः प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञः तदा उच्यते इति अत्र अन्वयः अस्ति वेङ्कटराव महोदय कथम् इदानीम् अवगतं खलु अवगतं सम्यक् आकाङ्क्षा आकाङ्क्षा इति पुनः पुनः वयम् अभ्यासं कुर्मः चेत् तदा आकाङ्क्षापद्धतिः मनसि सम्यक्तया दृढतया तिष्ठति अनन्तरं वाक्यानाम् अर्थस्य अवगमनमपि सरलतया भवति आकाङ्क्षा इति वाक्यविश्लेषणम् अन्यानि तत् पद्धतिः अस्ति खलु पद्धत्यां किं किं भवति इदानीं पदच्छेदः सन्धिः सामान्यार्थः सामान्यार्थः वाक्यविश्लेषणं वाक्यविश्लेषणं वाक्यविभागः वाक्यविभागः प्रतिपदार्थः प्रतिपदार्थः आकाङ्क्षा आकाङ्क्षा अन्वयम् अन्वयः अन्वयः तात्पर्यं तात्पर्यं व्याकरणं व्याकरणं व्याकरणांशः उत्तमं उत्तमम् अत्र पुस्तके तु परिचयः इति पुस्तकमस्ति तत्र तु प्रायः चत्वारः स्तराः एव सन्ति तत्र प्रदर्शितं पश्यामः एकवारम् महोदय एकः प्रश्नः वदतु अन्वयरचना अत्र तत्र एव इति शब्दः अस्ति आत्मन्येव आत्मना तत्र किमर्थम् अथवा कस्मै एवम् अस्ति आत्मनि इति शब्दस्य निमित्तं वा अथवा आत्मना आत्मना एव वा आत्मनि एव वा इति प्रश्नः आत्मनि एव प्रश्नः एवम् अस्ति आत्मना एव वा आत्मनि एव वा खलु वि कान्ट् सेपरेट् तत्र विभागं कर्तुं न शक्नुमः आत्मनि एव आत्मना एव
both are correct. Atmani eva atmana eva. That's true. Prashnaha avagataha khalu. So eva alone iti. So sometimes alone it has to go only with a particular word, no? So tasya nimittaha. So it goes with both. Atmani eva, atmana eva, santushtaha, tushtaha asti. Dhanyavada. Astu, atra, pashyamaha. Parichayaha iti pustake. Mama chitram drishyate va? Sanganaka chitram drishyate va? Astu. Atra evam likhitam asti. Pada vibhagaha itikte padachedaha sandhihi cha. Padachedaha. Sandhihi atra na likhitam asti. Sandhi vishayam nasti. Pratipadarthaha. Tatparyam. So they have simplified it. So giving 6 steps, 7 steps. Here they are saying 3 steps atra. Atra. Rini eva likhitam asti. Purvam dishtavan prayaha. Anvayaha asti. Anvayaha asti. Anvayaha. Pratipadartha tatparyam. Padavibhagaha. Pratipadartha. Tatparyam anvayaha. Anvayaha. Atrasti anvayaha. So even here you must have it. Putragata mandat. Atra prayaha tasya lopaha bhavat. They forgot to write the anvaya. Hello. Anvaya nasti atra. Astu. So yadi parichayaha iti tatra asti yadi prayaha. So here the content is only 4 steps. Padavibhagaha. Pratipadartha. Anvayaha tatparyam. Anvayaha tatparyam. So it'd be easy for you to do that once you see all the full steps. Akanksha atra likitam nasti. So they don't expect you to do akanksha. Uttava. Prashna santiva? Venkatrava Mahodaya? Avidam. So I'll send you a sample of the work I used to do of the Bhagavad Gita shlokas. I opened a book, new book, and then started Om Sri Ganeshaya Namaha. And then I started from the first verse. So nice to do that. I have good memories of that, doing that. Astu. Anvaya Rachana Iti Tatra. Astu. Idanim eka krida asti. Krida bhava. Astu. Astu. Idanim mama chitram drishyate va?
आम मास्टर अत्र पदबंधः इति नाम अस्तु संदेहे संधिकार्यं कृत्वा पदस्य समीकरण कुत्र पदम् अस्ति इति दृष्ट्वा लेखनीयं तदेव प्रथमम् अस्तु भाग्य प्रथमम् अत्र अस्ति खलु कियत एति संधिकार्यं किं तत्र कियता एति यान्तावान्तदेशसन्धि यान्तावान्तदेशसन्धि कियता एति वृद्धि वृद्धिसन्धि सन्धि ओके सारी ओ या सारी आ प्लस ए या कियता एति पूर्णं किं सन्धिकार्यं कृत्वा कुत्र अस्ति कियत इति चतुर्थं रो चतुर्थं वाक्यं चतुर्थं वाक्यं रो वाक्यं स्तम्भः कालं स्तम्भः रो वाक्यं कालं स्तम्भः चतुर्थे वाक्ये अत्र दक्षिणतः द्वितीयं स्तम्भं स्तम्भे अस्ति कियतैति कियतैति सब्मिट् कुर्मः वा प्रेषयामः वा अस्तु सम्यक् अस्तु अग्रे भानु प्रति ईक्षणं प्रति क्षणं सवर्ण दीर्घ सन्ति प्राप्तम् अहं द्रष्टुं न शक्नोमि एवं वा आम् षष्टिः षष्टिः रो षष्टिः स्तम्भं स्तम्भं नास्ति षष्टे वाक्ये प्रथमस्तम्भं प्रतीक्षणं प्रतीक्षणं सम्यक् अग्रे रक्षणेन प्लस् एव रक्षणेनैव वृद्धिसन्धि सम्यक् पञ्चम त्रीणि स्तम्भः तिस्रः स्तम्भः रक्षणेनैव ओ मास्तु मास्तु रक्षणेनैव क्षणेनैव सम्यक् अग्रे वेङ्कटरामन् महोदय गुरु बावः गुरौ बावः गुरुभावः गुरौ गुरु अभावः उकारः अकारः अस्य सन्देहे प्रसक्तिः अस्ति अत्र गुरौ प्लस् ऊ प्लस्
उप्रसाद गुरु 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 का गुरु सन्देहनाम किम् सन्देहः नाम यण् सन्धि प्राप्तं नवमं वाक्ये पञ्च सम्यक् भाग्य अभाव अर्थम् अभावार्थं सवर्णदीर्घसन्धि अभावार्थं अन्तिमवाक्ये दक्षिणतः चतुर्थ अभावार्थं तौ प्लस एतैः तौ प्लस एतैः तावेतैः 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 वान्तादेशसन्धिः यान्तवान्तादेशसन्धिः अस्तु अस्तु षष्ठे यान्तवान्तादेशसन्धिः अथवा सन्धेः अन्यं नाम किम् अन्यं नाम अयवायसन्धिः वा अयवायावसन्धिः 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 तावेतैः उत्तमम् षष्ठे स्तम्भे द्वितीये पङ्क्ते आरभ्य तावेतैः उत्तमं सम्यक् तैः आलोकितं तैर्ह्यालोपितम् सम्यक् तैर्ह्यालोपितं यणसन्धि इकारस्य आकारस्य संहितायां यकारः भवति कस्य यकारः भवति कस्य स्थाने यकारः भवति इकारस्य आकारस्य स्थाने यकारः भवति तैः आलोकितम् इकारस्य स्थाने यकारः भवति इकारस्य स्थाने एव यकारः भवति तदेव भवति तत्रैव तिष्ठति यकारः भवति या तैः आलोकितं अतः तैः आलोकितं
चतुर्थं वाक्यं पूर्णं चतुर्थं वाक्यं तैर्या लो चतुर्थं वाक्यं तैर्या लोकिता सम्यक् अग्रे वेङ्कट्रामहोदय एतस्य आलोचनं दीर्घसन्धि सम्यक् भाग्य वृतौ प्लस् एतौ वृतावेतौ व्यान्तवान्तादेश सन्ति प्रथम प्रथम स्तम्भे प्रथम पङ्क्ते आरभ्य वाक्यमपि वृतावेतौ वृतावेतौ वृतौ एतौ एतौ वृतौ वृतावेतौ प्रतीको असौ प्रतीकोऽसौ पूर्वरूपसन्धिः तत्र अकारस्य स्थाने विकल्पेन अवग्रहः द्वितीयस्तम्भे एकनिमिषं तिष्ठतु प्रतीको असौ ओकार अकारयोः स्थाने पूर्वरूपः ओकारः भवति सो द वे टु से इट् इस् दट् ओकार अकारयोः स्थाने द्वयोः अक्षरयोः द्वयोः वर्णयोः स्थाने पूर्वरूपः किम् अस्ति तत्र पूर्वरूपस्य वर्णस्य आदेशः भवति अस्तु अस्तु एकादेशः इति अत्र एकादेशः एकादेशः द्वयोः वर्णयोः स्थाने एकस्य वर्णे वर्णस्य एव आदेशः एकादेशः सम्यक् प्रतीको असौ प्रतीकोऽसौ द्वितीयस्तम्भे प्रतीकोऽसौ प्रतीकोऽसौ अग्रे प्रभा प्लस् आवलिः प्रभावलिः सवर्णदीर्घसन्धि सवर्णदीर्घसन्धि प्रभावलिः प्रथम प्रथमस्तम्भे षष्टिः षष्टमवाक्ये षष्टमे वाक्ये षष्ठे वाक्ये क्षम्यतां षष्ठे वाक्ये षष्ठे वाक्ये किं तत् किं कथं वद वक्तव्यम् इदानीं षष्ठं वाक्यं षष्ठे वाक्ये षष्टमे वाक्ये मास्तु षष्ठे वाक्ये स्त्रीलिङ्गे किं षष्ठी अस्ति खलु षष्ठी षष्ट्यां षष्ट्यां तिथौ षष्टीतिथिः इति वदन्ति खलु षष्टीतिथिः षष्ट्यां तिथौ इति तत्र अग्रे वेङ्कटरामहोदय प्रभा आवलिः प्रभावा
ಆಕಾರಃ ಅಸ್ತಿ ಆಕಾರಃ ಆಕಾರಃ ಅಸ್ತಿ ದ್ವೌ ಅಪಿ ಸವರ್ಣೌ ಆವೇವ ಪ್ರಭಾವಲಿಃ ಪ್ರಭಾವಲಿಃ ಪೂರ್ವಂ ಸಬ್ಮಿಟ್ ಕೃತವಂತ ಭಾವಲಿಹಿ 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 45, 46, 47, 48, 49, 50, 51, 52, 53, 54, 55, 56, 57, 58, 59, 60, 61, 62, 63, 64, 65, 66, 67, 68, 69, 70, 71, 72, 73, 74, 75, 76, 77, 78, 79, 80, 81, 82, 83, 84, 85, 86, 87, 88, 89, 90, 91, 92, 93, 94, 95, 96, 97, 98, 99, 100, 101, 102, 103, 104, 105, 106, 107, 108, 109, 110, 111, 112, 113, 114, 115, 116, 117, 118, 119, 120, 121, 122, 123, 124, 125, 126, 127, 128, 129, 130,
इदानीं कः वक्तुम् इच्छति? वेङ्कटरामहोदय वा? हरे हरे अस्मानव ये आय comes ai ai ekarasya ai bhavati hara haraisma hara hara ai hara hara purva roopa sara harai smanava harayasmanava anava ara adesha eva a ai bhavati athava harayasman purva roopa sara harayasmanava harayasmanava हरे अस्मानव इत्युक्ते किं हरे अस्मानव इत्युक्ते किम् अर्थः किम् अस्मान् अस्मान् रक्षतु अस्मान् रक्ष सम्बोधनं सम्बोधनं हरि हरिशब्दस्य सम्बोधनं अनन्तरम् अस्मानव अस्मानव अस्मान् अव मां रक्षतु इत्युक्ते रक्ष पालय इति मध्यमपुरुषः एकवचनं हरे रक्ष मां रक्ष अस्मान् रक्ष अत्र प्रोटेक्ट् अस् अतः कस्य सन्धिः अत्र का सन्धिः पूर्वरूपसन्धि वा पूर्वरूपसन्धि खलु यान्तादेशवान्तादेशसन्धिः इति दृश्यते पूर्वरूपसन्धिः इति विल् सुपर्सीड् यान्तादेशवान्तादेशः इस् इट् नाट् अन्तावान्तसन्धि अत्र अस्ति खलु न आक्चुलि या अत्र अस्ति खलु ए पूर्वरूपसन्धिः हरे अस्मानव हरे स्मानव अवगतं वा वेङ्कट्राम् महोदय श्रूयते वा श्रूयते वा श्रूयामि अस्तु हरे हरे स्मानव हरे स्मानव ह रे स्मा न व हरे स्मानव सम्यक्
Mesho. Mesho plus ayam. Mesho yam purvarupa sandhi. Okarasya akarasya sthane purvarupam adeshah asti. Okarah adeshah asti. Mesho yam. రివర్స్ ఓకే పంచమ పంక్తి చతుర్థ స్తంభే చతుర్థే స్తంభే సమ్యక్ మేషోయం మేషో సమ్యక్ అయం మేషః మేషః ఇత్యక్తి గోట్ అజః అయం అజః रमा प्लस एषः महोदय ततः पूर्वम् एकः प्रश्नः 12th अरे प्लस् अस्मानव तत्र प्रायः अहं कक्षायां न अभवं तस्मात् अहं न जानामि परन्तु ऐ आदेश अथवा यान्तादेश वान्तादेश सन्धिः न प्रवर्तते वा पूर्वरूपसन्धिः इति अत्र पदान्ते यदि पदान्ते वर्तते तदा पूर्वरूपसन्धिः अत्र प्रायः विकल्पः अस्ति प्रायः विकल्परूपमस्ति हरयस्मान् अथवा हरे अस्मान् विकल्परूपः सो देयर इट्स एन ऑप्शनल फॉर्म आई थिंक I will check that and let you know. But it's a very, that's typically, that is a prasiddha. So whenever this thing comes, atra purvarupa sandhi prasiddha asti tatra. So I will confirm to you if this is optional or not. I have written here it is optional. Dhanyavada. अस्तु रमा प्लस ईशः रमेशः गुणसन्धिः अत्र आकार ईकारयोः स्थाने एकारः एकादेशः रमेशः अत्र पञ्चम्यां पङ्क्तौ सम्यक् रमेशः लक्ष्मण वृत्था प्लस् ईशः वृत्था प्लस् ईकः पुनः वदतु वृथा मास्तु वृथा प्लस् इह वृथा इह कस्य सन्देहे प्रसक्तिः अत्र गुणसन्धिः वृथेः प्र
प्रथम पंक्तियां प्रथम स्तंभे एव शिक्षण आम वृते आम इदानीं दृष्टवान् अवग्रहः कंपल्सरी नास्ति इति अवग्रह कंपलसरी नास्ति तत्तु जानीमः किन्तु पूर्वरूप संधिः इज दैट ऑप्शनल और नॉट दैट इज द क्वेश्चन दैट इज तत्र यांतादेश वांतादेश संधिः अपि भवितुम् अर्हति खलु किं तत् तत्र हरे अस्मान् हरयस्मान् हरयस्मान् अण्ड् देन् यकारस्य लोपः अपि तत्र विकल्परूपम् अस्ति हर अस्मान् सो त्री फार्म्स् हरयस्मान् हर अस्मान् देन् अत्र पूर्वरूप सन्ति हरेस्मान् ओके सो ऐ थिङ्क् दिस् पूर्वरूप सन्ति इस् द वन् दट् सूपर्सीड्स् दीस् अदर् टु सो वी विल् वी नीड् टु चेक् दट् औट् If you can check it, let me know. Astu, agree. Kaha? Vedasi ayata e pururupa a ऐ आदेश सन्धि कस्य स्थाने ऐ आदेशयत वेदस्यायत वेदस्यायत सन्देह नाम सम्यक् भाग्य रमते इह ज्ञान्तवान्तदेशसन्धि रमतैः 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 पञ्चमे पङ्क्ते तृतीयस्तम्भे आरभ्य उपरि रमतैः रमतैः सम्यक् रमतैः तस्य विकल्परूपं किं रमतैः रमतैः रमत इह रमतैः भारी प्लस् आशयः अत्रापि यन् सन्धिः इकारस्य स्थाने यकारः वार्याशयः वार्याशयः सम्यक् अष्टम्यां पङ्क्त्यां वार्याशयः सम्यक् लघु प्लस् उपकारः लघु लघु उपकारः
लघु उपकार सवर्ण दीर्घ संधि सवर्ण दीर्घ संधि दशम दशम वाक्य दशमे वाक्य प्रथम लघुपकार सम्यक् वेंकटरामहोदय प्लस आउ ये यथावता सन्ति औ आदेशः भवति नवतयः नतौ नतौ यान्तादेशवान्तावत् सम्यक् पदबन्धः इति प्रायः तस्य नाम क्रीडायाः नाम पदबन्धः अस्तु अस्तु एकं चलनचित्रं पश्यामः लघु अतिलघु अस्तु श्रूयते वा अस्तु एकः काकः अस्ति काकस्य पिपासा भवति अत्र पश्यति जलं नास्ति तत्र पश्यति जलं नास्ति सर्वत्र पश्यति जलं नास्ति आलोचयति नगरं गच्छति नगरे गृहस्य उपरि घटम् अस्ति घटे किञ्चित् जलम् अस्ति अत्र पश्यति तत्र पश्यति सर्वत्र पश्यति तत्र दूरे शिलाखण्डं पश्यति चञ्चुना स्वीकरोति घटे स्थापयति चञ्चुना स्वीकरोति घटे स्थापयति चञ्चुना स्वीकरोति घटे स्थापयति तदा जलम् उपरि आगच्छति काकस्य सन्तोषः भवति जलं पिबति गृहं गच्छति धन्यवादः अस्ति एकः सम्यक् वदति खलु बालः अति सम्यक् तस्य धैर्यं पश्यतु किमपि संशयः नास्ति मनसि सः सम्यक्तया वदति काकस्य कथा अस्तु अस्तु अन्वयरचनां वयं कृतवन्तः प्रायः
अवकाशं भवति चेत् वयं पुनः पुनः अभ्यासमपि कुर्मः. अभ्यासं करणेन एव तस्य पद्धतेः अवगमनं भवति. अनन्तरं यदि वयं शास्त्रं पठामः वा भगवद्गीतां वा शङ्करभगवत्पादस्य भाष्यं पठामः वा किमपि पठामः चेत् अर्थस्फुरणं भवति. वाक्यस्य अर्थं कथम् अस्माभिः अवगन्तव्यम् इति पद्धतिः वेरि वेरि नेसेसरि, वेरि नेसेसरि. सो वेन्नेवर् अत्रापि सो शङ्करभाष्यं टुडे देर् इस् अ क्लास् कठोपनिषत् क्लास्. सो तत्र पुनः वाट् ऐ डू इस् ऐ स्टडी द भाष्यम्, ऐ रैट् द अन्वय, and then I write the meaning, and then I go and tell Swamiji that. Swamiji will ask me. There are only two students in the class, myself and another person. So atra tatra vayam aham vadami tatra vakyas vakyanam artaha ke iti anantaram swaminaha, then he will correct me, he will add to the meaning, he will say Pujya Swamiji said this, then Siddhavodhananda ji said this, like that he will say. So like that kind of a discussion we are having. So there all Shankara's prose, full prose. So tatra, then we have to get, his sentences are all big sentences. It just goes for over several lines, it goes sometimes. They don't write full stop also. They don't have a habit of writing full stop, I think. So you must find out where is the full stop. Where should I stop this thing? Where is it going to stop? You have to look for it. So, samyak. Astu, prashnaha santi va? Samchaya santi va? Astu. Milamaha. Punaha. Om Purnamada Purnamidam Purnat Purnamudachyate. पूर्णस्य पूर्णमादाय पूर्णमेव वशिष्यते. ओम शांति शांति शांति. हरि ओम. श्री गुरुभ्यो नमः. हरि ओम.